कृष्णा मूर्तिर्हि धर्मगृहिणी सुशिवे भवन्तं नारायणं नरसखं ना महितानुभावं यज्जन्मनि प्रमुदिताः कृततुर्यघोषाः पुष्पोत्करान् प्रवभ्रुषुर्नु न भुः कृष्णा दैत्यं सहस्रकवचं कवचैः परीतं सहस्रवत्सर तपःसं मराभिलव्यैः पर्याय निर्मिततपः मरौ भवन्तौ शिष्टैककङ्कटममुं सलीलं कृष्णा अन्वाचरन्नुपदशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बद्रिकाश्रममद्यवात्सीः शक्रोथते शमतपो भल दिव्याङ्गना कृष्णा कामो कान्ता कान्ताकटाक्षविशिकैर्विकसद्विलासै विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयाथ जगदे मृदुहासभाजा कृष्णा भीत्यालमङ्गज वसन्तसुराङ्गनाभो मन्मानसं त्विहजुषु ध्वमिति ब्रुवाणः त्वं विस्मयेन परितस्तुवतामथैषां प्रादर्शयः स्वपरिचारककातराक्षीः कृष्ण सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तां त्वया च जगृहुस्रः पव इव सर्वा सर्वासि गर्वशमनीं पुनरुर्वशीं तां कृष्णा दुष्टोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनि भवन्महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वत्तोदिको वरद कृष्णतनुस्त्वमेव कृष्ण दक्षस्तु धातुरतिलालनय रजोन्धो नात्या धृतस्त्वयि च कृष्णमसान्तिरासीत् येनधस भवत्तनुमेव शर्वं यज्ञे च वैरपि शुने स्वसुतां जमानीत् कृष्णा ृद्देशमर्दितमकसत्कृतशीर्षो देवप्रसादित हरिदहरा दध जीवः क्रतुवर पुनरापशान्तिं स त्वं प्रशान्ति कर पाहि मरुत्पुरेशा कृष्णा नरनारायण दशकं समाप्तं हरे कृष्ण